ॐ श्रीजटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं अहं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहम् जटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहं जटाधरं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहम् ॐ श्रीजटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं अहं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहम् जटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमामिहं जटाधरं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहम् ॐ श्रीजटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं अहं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहम् जटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमामिहं जटाधरं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहम् ॐ श्रीजटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं अहं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमामिहम् जटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमामिहं जटाधरं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहम् ॐ श्रीजटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं अहं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमामिहम् जटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमामिहं जटाधरं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं हस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहम् ॐ श्रीजटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं अहं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहम् जटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमामिहं जटाधरं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहम् ॐ श्रीजटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं अहं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमामिहम् जटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेह, महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहं जटाधरं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं अहं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहम् ॐ श्रीजटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहं जटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहं जटाधरं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं अहं भजे जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहम् ओम श्री जटाधारम पांडुरागम कृपानिधि सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहं जटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमामिहं जटाधरं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं, दत्तात्रेयं नमाम्यहम् ॐ श्रीजटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमामिहं <णवाराग गोनेदिन>।. जटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं <णवारी> देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमामिहं जटाधरं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं अहं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहम् ओम श्री जटाधारम पांडुरागम कृपानिधि सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहं जटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नम नमाम्यहं जटाधरं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहम् ॐ श्रीजटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं अहं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहं जटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नम नमाम्यहं जटाधरं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं, दत्तात्रेयं नमाम्यहम् ॐ श्री जटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं अहं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमामिहम् जटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमामिहं जटाधरं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहम् ॐ श्रीजटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं अहं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहम् जटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमामिहं जटाधरं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं हस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहम् ॐ श्रीजटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं अहं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहं जटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहं जटाधरं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं, दत्तात्रेयं नमाम्यहम् ॐ श्रीजटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं अहं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमामिहम् जटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहं जटाधरं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहम् ॐ श्रीजटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं अहं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहम् जटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेय महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहं जटाधरं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं अहं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहम् ॐ श्रीजटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहं जटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमामिहं जटाधरं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं अहं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहम् ॐ श्री जटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं अहं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमामिहम् जटाधारं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमामिहं जटाधरं पाण्डुरागं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं महं भजे जटाधारं पाण्डुरङ्गं शूलहस्तं स्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयं नमाम्यहम्